एकादशस्कन्धः अथाष्टमोऽध्यायः 8th chapter श्लोका 1 ब्राह्मण उवाच सुखमैन्द्रियकं राजन् स्वर्गे नरक एव च देहिनां यद्यथा दुःखं तस्मान्न इच्छेत तद्बुधः तस्मान्न इच्छेत तद्बुधः ग्रासं सुमृष्टं विरसं महान्तं स्तोकमेव वा यदृच्छयैवापतितं ग्रसेद्राजगरो क्रियः शयिताहानि भूरीणि निराहारोऽनुपक्रमः यदि नोपनमेग्रासो महाहिरिवदिष्टभुक् ओजस्सहो बलयुतं बिभ्रद्देहमकर्मकम् शयानो वीतनिद्रश्च नेहेतीन्द्रियवानपि मुनिः प्रसन्न गंभीरो दुर्विगाह्यो दुरत्ययः अनन्तपारो यक्षोभ्यः स्तिमितो दैवार्णवः समृद्धकामो हीनो वा नारायण परो मुनिः न उत्सर्पेत न शुष्येत सरिद्भिरिव सागरः समृद्धकामो हीनो वा
दृष्ट्वा स्त्रियं देवमायां तद्भावैरजितेन्द्रियः प्रलोभितः पतत्यन्ते तमस्यग्नौ पतङ्गवत् योषिद्हिरण्याभरणाम्बरादिद्रव्येषु माया रचितेषु मूढः प्रलोभितात्मा ह्युपभोगबुद्ध्या पतङ्गवन्नश्यति नष्टदृष्टिः स्तोकं स्तोकं ग्रसे ग्रासं देहो वर्तेत यावता गृहाण हिंसन्नातिष्ठेद्वृत्तिं माधुकरी मुनिः अनोभ्यश्च महद्भ्यश्च शास्त्रेभ्यः कुशलो नरः सर्वतः सारमादद्यात् पुष्पेभ्य इव षट्पदः सायन्तनं श्वस्तनं वा न सङ्गृह्णीत भिक्षितम् पाणिपात्रो धरामत्रो मक्षिकेव न सङ्ग्रहीत् सायन्तनं श्वस्तनं वा न सङ्गृह्णीत भिक्षुकः मक्षिका इव सङ्गृह्णन् सह तेन विनश्यति
तथापि युवतीं भिक्षुः न स्पृशेदारवीमपि स्पृशन् करीव बध्येत करिण्या अङ्गसङ्गतः नाधिगच्छेत् श्रियं प्राज्ञः कर्हिचित् मृत्युमात्मनः बलादिकैः सहन्येत गजैरन्यैर्गजो यथा न देयं नोपभोग्यं च लुब्धैर्यद्दुःखसञ्चितम् भुङ्क्ते तदपि तच्चान्यो मधुहेवार्तविन्मधु सुदुःखोपार्जितैर्वित्तैः आशासानां गृहाशिषः मधुहेवाग्रतो भुङ्क्ते यतिर्वै गृहमेधिनाम् ग्राम्यगीतं न शृणुयाद्यतिर्वनचर क्वचित् शिक्षेत हरिणाद्बद्धान् नृगयोर्गीतमोहितात् प्रत्यवादित्र गीतानि जुषन् ग्राम्यानि योषिताम् आसां क्रीडनको वश्य ऋष्यशृङ्गो मृगीसुतः जिह्वयातिः प्रमाथिन्या जनो रसविमोहितः मृत्यु
मृच्छति असद्बुद्धिः मीनस्तु बडिशैर्यथा इंद्रियाणि जयन्त्याशु निराहारा मनीषिणः वर्जयित्वा तु रसनं तन्निरन्नस्य वर्धते तावद्जितेन्द्रियो स्याद् विजितान्येन्द्रियः पुमान् न जयेत् रसनं यावज्जितं सर्वं जिते रसे पिङ्गळानामवेश्यासीद् विदेहनगरे पुरा तस्या मे शिक्षितं किंचित् निबोध नृपनन्दन तास्वैरिण्येकदा कान्तं संकेतको उपनेष्यति अभूत्काले बहिर्द्वारि बिभ्रति रूपमुत्तमम् मार्ग आगच्छतो वीक्ष्य पुरुषान् पुरुषर्षभ तान् शुल्कदान् वित्तवतः कान्तान् मेने अर्तकामुका आगतेषु अपयातेषु सा संकेतोपजीविनी अप्यन्यो वित्तवान् कोऽपि मामुपैष्यति भूरिदः
एवं दुराशया ध्वस्तनिद्राद्वार्यवलम्बति निर्गच्छन्ति प्रविशति निशीतं समपद्यत तस्या वित्ताशया शुष्यते वक्त्रायादीनचेतसः निर्वेदः परमो जज्ञे चिन्ता हेतुः सुखावहः तस्या निर्विन्न चित्ताया गीतं शृणु यथा मम निर्वेद आशापाशाना पुरुषस्य यथा ह्यसिः न हि अंगाजात निर्वेदो देहबन्धं जिघासति यथा विज्ञानरहितो मनुजो ममतां नृप पिंगल उवाच अहो मे मोहविततिं पश्यता विजितात्मनः या कान्तादसतः कामं कामये येन बालिशा तन्तं समीपे रमणं रतिप्रदं वित्तप्रदं नित्यमिमं विहाय अकामदं दुःखभयादिशोकमोहप्रदं तुच्छमहं भजे अहो मयात्मा परितोपितो वृता सांख्येत्य वृत्त्याति विगर्ह्य वार्तया
त्रैनानराध्यार्थतृशोऽनुशोच्यात् क्रीतेन वित्तं रतिमात्मनेच्छति यदस्ति निर्मितवंशवंश्यस्तूणं त्वचा रोमनखैः पिनद्धम् शरन्नवद्वारमगारमेतत् विन्मूत्रपूर्णं मधुपैतिकान्या विदेहानां पुरे ह्यस्मिन्नहमेकैव मूढधीः यान्यमिच्छन्त्य सत्यस्मादात्पदात् काममच्युतात् सुहृद्वेष्टतमो नाथ आत्मा चायं शरीरिणाम् तं विक्रियात्मनैवाहं रमे अनेन यथा रमा यत्प्रियं ते व्यभजन् कामाये कामदानराः आद्यन्तवन्तो भार्याया देवा कालविद्रुताः नूनं मे भगवान् प्रीतो विष्णुः केनापि कर्मणा निर्वेदोऽयं दुराशाया यन्मे जातः सुखावहः मैवं स्युर्मन्दभव्यायाः क्लेशा निर्वेदहेतवः
येनानुबन्धं निर्विद्य पुरुषः सममृच्छति तेनोपकृतमादाय शिरसा ग्राम्य संगताः त्यक्त्वा दुराशा शरणं व्रजामि तमधीश्वरम् सन्तुष्टा श्रद्धदत्येतत् यथा लाभेन जीवति विहरामि यमुनैवाहम् आत्मनारमणेन वै संसारकूपे पतितं विषयैर्मुषिते क्षणम् ग्रस्तं कालाहीनात्मानं कोऽन्यस्त्रातुमधीश्वरः आत्मैव ह्यात्मनो गोप्ता निर्विद्येत यदाखिलात् अप्रमत्त इदं पश्येत् ग्रस्तं कालाहिना जगत् ब्राह्मण उवाच एवं व्यवसितमतिर्दुराशां कान्तदर्शजाम् चित्तोपशममस्थाय शय्यामुपविवेश सा आशा हि परमं दुःखं नैराश्यं परमं सुखम् यथा संचिन्त्य कान्ताशां सुखं सुष्पाप पिङ्गळा इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां
एकादशस्कन्धे अष्टमोऽध्यायः। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां